ओकारान्तः पुल्लिङ्गे स्त्रीलिङ्गे च गो शब्दः। ओकारान्तः पुल्लिङ्गे स्त्रीलिङ्गे च गो शब्दः। गौः गौः गावौ गावौ गावः। गावः। हे गौः हे गौः हे गावौ हे गावौ हे गावः। हे गावः। गां गां गावौ गावौ गाः गाः। गवा गवा गोभ्यां गोभ्यां गोभिः। गोभिः। गवे गवे गोभ्यां गोभ्यां गोभ्यः। गोभ्यः। गोः गोः गोभ्यां गोभ्यां गोभ्यः। गोभ्यः। गोः गोः गवोः गवोः गवां गवां गवि गवि गवोः गवोः गोषु गोषु गौः गावौ गावः। गौः गावौ गावः गौः गावौ गावः। हे गौः हे गावौ हे गावः। हे गौः हे गावौ हे गावः। हे गौः हे गावौ हे गावः। गां गावौ गाः गां गावौ गाः गां गावौ गाः। गवा गोभ्यां गोभिः। गवा गोभ्यां गोभिः गवा गोभ्यां गोभिः। गवे गोभ्यां गोभ्यः। गवे गोभ्यां गोभ्यः गवे गोभ्यां गोभ्यः। गोः गोभ्यां गोभ्यः। गोः गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः। गोः गवोः गवां गोः गवोः गवां गोः गवोः गवां। गवि गवोः गोषु गवि गवोः गोषु गवि गवोः गोषु। गौः गावौ गावः। हे गौः हे गावौ हे गावः। गौः गावौ गावः हे गौः हे गावौ हे गावः। गौः गावौ गावः हे गौः हे गावौ हे गावः। गां गावौ गाः गवा गोभ्यां गोभिः। गां गावौ गाः गवा गोभ्यां गोभिः। गां गावौ गाः गवा गोभ्यां गोभिः। गवे गोभ्यां गोभ्यः। गोः गोभ्यां गोभ्यः। गवे गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः। गवे गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः। गोः गवोः गवां गवि गवोः गोषु गोः गवोः गवां गवि गवोः गोषु। गोः गवोः गवां गवि गवोः गोषु। गौः गावौ गावः। हे गौः हे गावौ हे गावः। गां गावौ गाः गौः गावौ गावः हे गौः हे गावौ हे गावः। गां गावौ गाः गौः गावौ गावः हे गौः हे गावौ हे गावः। गां गावौ गाः गवा गोभ्यां गोभिः। गवे गोभ्यां गोभ्यः। गोः गोभ्यां गोभ्यः। गवा गोभ्यां गोभिः गवे गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः। गवा गोभ्यां
गोभिः गवे गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः गोः गवोः गवां गवि गवोः गोषु गोः गवोः गवां गवि गवोः गोषु गोः गवोः गवां गवि गवोः गोषु ओकारान्तः पुल्लिङ्गे स्त्रीलिङ्गे च गो शब्दः गौः गावौ गावः हे गौः हे गावौ हे गावः गां गावौ गाः गवा गोभ्यां गोभिः गवे गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः गोः गवोः गवां गवि गवोः गोषु